costume, very fun. ini kamu tambah dulu. अस्तु अद्य अहं नीलः शृगालः इति कथां श्रावयामि। एकवारम् एकः रजकः वस्त्रं क्षालयन् आसीत्। सः नीलवर्णीयजलं स्वीकृत्य वस्त्रं क्षालयन् आसीत्। वस्त्रक्षालनानन्तरं नीलवर्णीयं यत् जलम् आसीत् तज्जलं बृहत् पात्रे स्थापयित्वा अन्यत्र कुत्रचित् कार्यं कर्तुं गतवान्। तस्मिन्नेव समये एकः शृगालः इतस्ततः गच्छन् आसीत्। आगमनवेलायां सः न ज्ञातवान् तस्मिन् पात्रे अकस्मात् दुडुम् इति पतितवान्। अनन्तरम् उत्थाय पश्यति, सः शृगालः नीलवर्णीयः जातः। ओहो, मम स्वरूपमेव भिन्नं जातम् इति चिन्तितवान्। तदा सः एकां योजनां करोति। सः वनं प्रति गत्वा सिंहस्य समीपे वदति, अहम् इन्द्रलोकात् आगतः अस्मि। इन्द्रदेवः मामत्र प्रेषितवान् अस्ति। अतः इदानीं भवान् सिंहासनात् अवतरतु, अहम् अस्य वनस्य राजा भवामि इति वदति। तत् श्रुत्वा अस्य पशोः रूपं दृष्ट्वा नीलवर्णीयः अस्ति एषः पशुः, बहु विचित्रः पशुः अस्ति एषः। एषः कः अस्ति इत्येव सर्वे प्राणिनः न ज्ञातवन्तः। तदा सः सिंहः अङ्गीकृतवान्, अस्तु तर्हि भवान् एव अस्य वनस्य राजा भवतु इति भीत्या सिंहः सिंहासनं त्यजति। तदा शृगालः सिंहासने उपविश्य राजा भवति। सर्वे प्राणिनः तस्य वचनं शृण्वन्ति। अस्य शृगालस्य महान् हर्षः, अहं राजा जातः इति। सर्वे प्राणिनः इदानीं मम वचनं शृण्वन्ति इति हर्षेण स्थितवान्। किञ्चित् दिनानन्तरं किं जातं, समीपे एव वने शृगालस्य समूहः आसीत्। रात्रिकालः आसीत्। शृगालः सिंहासने उपविश्य सभाचालनं कुर्वन् आसीत्। सर्वे प्राणिनः तत्रैव आसन्, तस्य पुरतः, शृगालस्य पुरतः। तदा समीपस्थवने शृगालस्य समूहः आसीत् खलु। ते सर्वे मिलित्वा ऊ इति शब्दं कृतवन्तः। तेषां शब्दं श्रुत्वा एषः शृगालः स्थातुमेव न शक्तवान्। अरे, मम परिजनाः शब्दं कुर्वन्तः सन्ति, अहमपि करोमि इति। सः राजा अस्मि, इन्द्रलोकात् आगतः अस्मि इति सर्वम् असत्यम् उक्तवान् आसीत् खलु। किमपि न स्मृतवान्, विस्मृतवान् सर्वं विस्मृत्य ऊ इति शब्दं कृतवान्। तस्य शब्दं श्रुत्वा सर्वे प्राणिनः ज्ञातवन्तः, एषः तु शृगालः अस्ति, शृगालस्य शब्दं करोति एषः, तर्हि एषः शृगालः अस्ति इति सर्वे प्राणिनः तं शृगालं ताडितवन्तः, दष्टवन्तः, मारितवन्तः अपि। इत्थं शृगालः स्वकीयवञ्चनया मरणं प्राप्तवान्। अतः बालाः, कदापि जीवने कस्यापि वञ्चना न कर्तव्या, विश्वासाघातः न कर्तव्यः। ज्ञातवन्तः खलु बालाः? जीवने कस्यापि न करणीया। धन्यवादः।